जय माता दी मित्रों, आज हम आपके लिए लेकर आए हैं नवरात्र के तीसरे दिन माँ चंद्रघंटा का दिव्य और वैदिक मंत्र, जिसका जाप करने से समस्त प्रकार के दुख और संताप माँ हर लेती है। इस मंत्र का मैंने 108 बार उच्चारण किया है, जिसको आप सुन सकते हैं और आप स्वयं भी कर सकते हैं। यह माँ चंद्रघंटा का महामंत्र है। तो चलिए शुरू करते हैं। पिंडज प्रवरारूढ़ा चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवरारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम चंद्रघंटेति विश्रुतः। पिंडज प्रवारूढ़ाः चंडकोपास्त्र केर्युतः प्रसादम तनुते मह्यम
चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रकेर्युतः प्रसादं तनुते मह्यं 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 चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रकेर्युतः प्रसादं तनुते मह्यं
चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः पिण्डस्प्रवरारूढः चण्डकोपास्त्रिकेर्युतः प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुतः। जय माता दी मित्रों।